दशकं 59 वेणुगानवर्णनं। त्वद्वपुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुमुहुः अन्वहं त्रियः मन्मथोन्मथितमानसाक्रमात् त्वद्विलोकनरता ततस्ततः। गोपिकास्तव नसेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः। वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनालिकां भारबाणनुत केचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुपूजितं। वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः। निर्विशङ्कभवदङ्गदर्शिनीः खेचरी खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यमिति नन्वमानयन्। आपिबेयमदरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेति आकुला मुहुरिमा समामुहन्। प्रत्यहं च पुनरित्तमङ्गनाः चित्तयो निजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्य मूढताम्। रागास्तावा जायते हि स्वभावात् मोक्षोपायो यत्न तस्यान्न वा स्यात्। तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश। श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।